वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु। वरुणाङ्गस्वरूपाय जीवनानां समाश्रय
पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु
वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु वरुणाङ्गस्वरूपाय जीवनानां समाश्रय पतिं जीवय कन्यायाः चिरं पुत्रं सुखं कुरु